एकनिमिषम्। तर्हि तत्र तेन कारणेन यद् नित्यमस्ति इति कृत्वा तस्य अपरमपि एकम् उक्तं, तेन अश्वपदविग्रहमपि दर्शयति। कारणं तद् अश्वपदमस्ति, तदेव नित्यमित्यस्य कारणं। यदि यदि नित्यं भवति चेत् तत्र यदा भवन्तः समासप्रकरणेपि पठितवन्तः स्युः, यत्र यत्र स्वपदविग्रहः नास्ति तद् नित्यमेव भवति। इत्युक्ते अश्वपदविग्रहं यस्य दर्शयति तद् वस्तुतः नित्यमेव भवति इति तदस्ति। तो पश्यतु भवन्तः तत्र कृत्या निर्वृत्तम् इति अत्र विग्रहवाक्ये किमस्ति? अत्र विग्रहवाक्ये स्त्रियां तिन् इति तिन्नन्तोऽयं कृतिशब्दः इति। कृति इति शब्दः अस्ति। कृति कृति इति तिन्नन्तः, स्त्रियां तिन् इति तिन्नन्तः कृतिशब्दः। तत्र तत्र विग्रहे अत्र तु पश्यतु डुकृञ्जकरणे इति धातु, डुकृञ्जकरणे इति धातोः द्वितः क्त्रि इति कृप्रत्ययान्तः शब्दः। तर्हि तत्र कृत्रि इति भवति। कृत्रि त्रिप्रत्ययान्तः शब्दः कृत्रि। भवन्तः कृत्रिमम् इति वयं सर्वदा प्रयोगं कुर्मः, वयं जानीमः वा कथम् एतस्य प्रत्ययः कः इति? तत्र कृत्रि इति भवति। कृत्रि इति शब्दात् मप् मप् भवति चेत् पकारस्य इत् भवति। तर्हि कृत्रिम कृत्रिम। तर्हि एवमस्ति। पश्यतु तत्र त्रयर्मप् नित्यं त्रिप्रत्ययान्त प्रकृतिकात् तृतीयान्तात् निर्वृत्ते अर्थे मप् स्यात् नित्यम्। अस्तु, पक्त्रिमम् इति पक्त्या निर्वृत्तम् इति अश्वपदविग्रहः। पक्त्या पक्त्या इति पच् धातु उत्तमागतं न पक्त्या इति। तत्र डुपचष् पाके इति धातु, डुपचष् इति धातु पाके इत्यर्थे अस्मात् त्रिप्रत्ययान्तात् मप्। तो पच् धातु, पच् धातोः त्रिप्रत्ययः भवति चेत् पक्त्रि इति भवति। पक्त्रि पच् त्रि भवति, चकारस्य कुत्वं भवति, तर्हि पक्त्रि इति भवति। पक्त्रि शब्दात् मप् प्रत्यय पक्त्रिमम् इति भवति। पक्त्र्या निर्वृत्तं यदा पाकं कृत्वा पक्त्रिमम् ओदनम् इति। तत्र यदा पाकं कृत्वा यद् भवति तद् पाकः करणीयः भवति तदर्थम्। एक वार्तिकमस्ति, भावप्रत्ययान्तात् मप् वक्तव्यः। भावप्रत्ययान्तशब्दाः भवन्ति खलु। भावप्रत्ययान्तशब्दाः यदा यदा भावे खञ् इति खञ् प्रत्ययान्तशब्दः पाकः त्यागः इत्यादि शब्दाः तत्र भवन्ति। तेभ्यः शब्देभ्यः तदेव भावप्रत्ययान्तात् किं भवति? भावप्रत्ययान्तात् इमप् वक्तव्यः निर्वृत्तम् इत्यर्थे। इमप् वक्तव्यः। निर्वृत्तम् इत्यर्थे तृतीयान्तात् भावप्रत्ययान्तात् इमप् वक्तव्यः इति सूत्रार्थः। अत्र नित्यमिति विषयः नास्ति। अत्र अत्र किं नास्ति? अत्र अत्र अश्वपदविग्रहं नास्ति। श्रूयते न? तत्र निर्वृत्तमित्यर्थे तृतीयान्तादिति शेषः। अत्र नित्यमिति न सम्बध्यते इत्यभिप्रेत्य लौकिकस्वपदविग्रहं दर्शयति। अर्थात् आचार्यः तत्र लौकिकविग्रहेण किं दर्शयितुमिच्छति, स्वपदविग्रहेण किं दर्शयितुमिच्छति? अत्र नित्यम् इति तु न अपि सम्बध्यते। अत्र नित्यविषयः नास्ति, वैकल्पिकमस्ति। सो भावप्रत्ययान्तशब्देभ्यः वार्तिकस्य अर्थः निर्वृत्तम् इत्यर्थे तृतीयान्तात् भावप्रत्ययान्तात् इमप् वक्तव्यः इति अस्ति।
तर्हि पाकेन निर्वृत्तं पश्यतु पाकः इति शब्दः पच धातोः भावे खञ् इति खञ् प्रत्ययान्तः शब्दः पाकः तस्मात् पाकेन निर्वृत्तम् इत्यर्थे पाकशब्दात् इमप् इति मकारस्य लोपः पाक इम यस्य इति च इति अकारलोपे पाक इम पाकिम पाकिम इति शब्दः भवति पाकिमम् इति पाकिमम् इति पाकेन निर्वृत्तं किमपि पाकिमं पाकिमं पाकिमम् ओदनं पाकिमः सूपः इत्यादि त्यागेन निर्वृत्तम् इत्यर्थे त्यागिमम् त्यागेन निर्वृत्तम् इत्यर्थे त्यागेन निर्वृत्तम् इत्यर्थे किं भवति तत्र त्यागिमम् इति शब्दः भवति त्यागेन निर्वृत्तं त्यागेन कृतं अस्तु अग्रे अग्रे गच्छामः अपमित्ययाचिताभ्यां कक्कणौ इति सूत्रम् कक्कणौ इति कक् अनन्तरं कन् इति प्रत्ययद्वयम् कक्कणौ इति सम्यक् अस्ति अपमित्ययाचिताभ्याम् इति अपमित्य याचिता इति शब्दद्वयम् अपमित्य याचिता अपमित्येति ल्यपन्तम् अव्ययमस्ति अपमित्यम् इति अपमित्य निर्वृत्तम् इति भवति यत्र यत्र ऋणम् इत्यादिकं स्वीकृत्य तद् यद् ऋणं स्वीकृतमस्ति तदेव रूपेण तत् प्रत्यर्पितम् इत्यर्थे अपमित्य शब्दस्य प्रयोगः भवति यद् ऋणं स्वीकृतं तदनन्तरं तदेव स्वीकृत अपमित्य तर्हि अपमित्य शब्दः अनन्तरं याचिताभ्यां तत्र किं भवति निर्वृत्ते अर्थे निर्वृत्ते तेन तद्धिताः ज्ञाप्रातिपदिकादिति सर्वम् अत्र अनुवर्तते सर्वम् अनुवर्तते अत्रापि तर्हि वार्तिकं पश्यामः तत्र अपमित्य इति प्रथमस्य निष्पत्तिः पश्यतु मेङ् धातु प्रणिधानं मेङ् धातु प्रणिधानम् इत्यर्थे तत्र इत्यस्मात् विनिमयार्थकात् उदीजां माङ्गो व्यतिहारे इति त्वा प्रत्यये पश्यतु इत्यस्मात् विनिमयार्थकात् उदीजां माङ्गो व्यतिहारे इति त्वा प्रत्यये गतिसमासे ल्यपि किं भवति मयदेरित्यन्यतरस्यामिति इत्वे ह्रस्वस्य इति कृति प्रत्यति तुकागमे अपमित्या इत्यव्ययम् इति तर्हि तत्र त्वातु सुङ्कसुनः इत्युक्तेरित्यर्थः तत्र तत्र एतद् अपमित्या इति शब्दस्य व्युत्पत्तिः किञ्चित् केवलम् एकवारं स्मरणे स्थापयतु मेङ् धातु कृतन्तप्रकरणे वयं पठामः कृतन्तप्रकरणं तु अहं पाठयामि तर्हि तत्र वयं पठामः इत्युक्ते भवताम् इदानीम् अग्रिम एकवर्षस्य कृते 6:30 निद्रा नास्ति इत्यर्थः मयदेरिदन्यतरस्यामि तत्र पश्यतु प्रक्रियां किं वदति रैट् मेङ् धातु प्रणिधाने इत्यर्थे तत्र इत्यस्मात् विनिमयार्थकात् धातोः उदीचां माङ्गो व्यतिहारे इति त्वा प्रत्ययः गतिसमासः ल्यप् मयदेरिदन्यतरस्यामिति इत्वं ह्रस्वस्य इति कृति तुक् इति सूत्रेण तुकागमः भवति एवं भवन्तः जानन्ति ह्रस्वस्य इति कृति तुक् इत्यादिकं भवन्तः जानन्ति अस्तु तर्हि एवं भवति अपमित्या इत्यव्ययं भवति त्वातोऽसुन्कसुनः इति अव्ययप्रकरणे अस्ति एतत् सूत्रं निर्वृत्तम् इत्यर्थे अपमित्य अव्ययात् प्रथमान्तात् याचितशब्दात् च तृतीयान्तात् कक् कञ्च यथासङ्ख्यं स्याताम् इति अर्थः इत्युक्ते अपमित्य शब्दात् कक् प्रत्ययः भवति अनन्तरं याचितशब्दात् कन् प्रत्ययः भवति सूत्रार्थः पश्यतु
सूत्रार्थं पश्यतु। निर्वृत्तमित्यर्थे अपमित्या इत्यव्ययात् प्रथमान्तात् याजितशब्दात् च तृतीयान्तात् कक् कञ्च यथासंख्यं स्याताम् इत्यर्थः। अपमित्ये इत्यंशे तृतीयान्तत्व असम्भवात् प्रथमादिति लभ्यते। अर्थात् तत्र तृतीया इति तु न भवति, कारणं तत्र अव्ययः अस्ति खलु तेन। तर्हि तत्र पश्यतु सूत्रार्थ तत्र उदाहरणं पश्यतु। अपमित्य इति शब्दः, अपमित्य इति शब्दस्य अपमित्य शब्दात् अनेन सूत्रेण कक् प्रत्ययः भवति। कक् प्रत्ययः कन् प्रत्यये भेदः, एकत्र आदिवृद्धिः भवति, अपरत्र आदिवृद्धिः न भवति इति भेदः। तर्हि अपमित्य कक्, आपमित्य इति भवति, आपमित्याक आपमित्यक। पुनः किमस्ति? अग्रिमं याचित शब्दः। याचित शब्दादपि एवमेवं भवति। अतः तत्रापि एवं याचितम् इत्युक्ते याचितेन निर्वृत्तं। तत्र वस्तुतः तस्य अर्थः एवं भवति, यत्किमपि याचितं स्वीकृतं तत् प्रत्यर्पणं न जातम् इति, तस्मिन् अर्थेपि याचित इति तत्र एकः प्रयोगः अस्ति। तत्र यद् याचितमस्ति तद् दातुं न शक्यते, प्रत्यर्पयितुं न शक्यते, तादृश अर्थे अयं प्रयोगः अस्ति। याचितेन निर्वृत्तम्, अर्थात् यदि याचितं तेन तत् कार्यं सम्पादयति। याचितेन निर्वृत्तम् इति याचितक याचितक इति रूपं भवति। याचितक, याचितेन निर्वृत्तं याचितकम् इति। अस्तु, तावदेव अस्ति। इदानीं वयम् अग्रे अग्रे गच्छामः। भिन्नभिन्नविषयाः भवन्ति। संसृष्टम् इत्यर्थे भवति। संसृष्टम् इत्यर्थे तत्र पश्यतु। संसृष्टम् इत्यर्थे तेन, तत्रापि तेन ठक् तद्धिताः इत्यादिकम् अनुवर्तते। संसृष्टम् इति मिश्रीकृतम् इत्यर्थः। संसृष्टम् इत्युक्ते मिश्रीकृतम् इत्यर्थे। दध्ना संसृष्टं दाधिकम्। यदा दध्ना संसृष्टम् ओदनं दाधिकम् अथवा मिश्रीकृतम् इत्यर्थे संसृष्टे अर्थे ठक् प्रत्ययः भवति। संसृष्टम् इत्यर्थे तृतीयान्तात् ठक् इत्यर्थः। संसृष्टम् इत्यर्थे तृतीयान्त। इदानीं पश्यतु, दध्ना संस्कृतम् इति पूर्वमागत। इदानीं दध्ना संसृष्टम् इत्यर्थे दाधिकम् इति रूपं भवति। दध्ना संसृष्टम्। दध्ना संस्कृतम् इत्युक्ते तद् यदा यदा तद् संस्कारः कृतः अस्ति, यदा तत्र अत्र मिश्रीकरणं कृतमस्ति इति तत्र। तर्हि तत्र किं भवति? संसृष्टम् इत्यर्थे रूपं तु दधि इदानीं वक्तव्यं नास्ति, भवन्तः जानन्ति। दधि शब्दात् ठक् प्रत्ययः भवति चेत् दाधिकम् इति रूपं भवति। चूर्णाद् इनिः, चूर्णैः संसृष्टम् इत्यर्थे चूर्णैः संसृष्टाः। यदा यदा अपूपः भवति तत्र चूर्णं मिश्रितं सृष्टमस्ति। तत्र वस्तुतः यदा तण्डुलचूर्णेन वा उडुद् तस्य तत्र तेन करणीयं, तत्र किञ्चित् गोधूमः अपि योजितः इति चिन्तयतु। तर्हि चूर्णैः संसृष्टाश्च चूर्णिनः इति अपु इनि प्रत्ययः भवति। चूर्णशब्दात् चूर्णैः संसृष्टाः इत्यर्थे इनि प्रत्ययः भवति। चूर्णशब्दात् इनि तृतीयान्त। संसृष्टम् इत्यर्थे तृतीयान्तात्, पश्यतु अत्र संसृष्टम् इत्यर्थे तृतीयान्तात् चूर्णाद्, तृतीयान्तात् चूर्णाद् इनिः स्यात्।
इनिः स्यात् तृतीयान्तात् चूर्णात् इनिः स्यात् तर्हि किं भवति तर्हि तत्र किं भवति रूपं किं भवति अत्र चूर्णशब्दः चूर्णशब्दात् इनि प्रत्ययः चूर्ण इनि चूर्ण इन् तत्र पुनः एवं भवति स्यति चेत् अकारलोपः चूर्णिन् इति शब्दः भवति तस्य बहुवचने चूर्णिनः चूर्णिनौ चूर्णिनः इति तत्र चूर्णिनौ चूर्णिनः इति इन् प्रत्ययः लवणात् लुक् भवति लवणशब्दात् लवणेन संसृष्टः इत्यर्थे यः प्रत्ययः भवति तस्य प्रत्ययस्य लुक् लोपः भवति तर्हि लवणेन संसृष्टः लवणः सूपः इत्युक्ते लवणः तत्र मिश्रीकृतः अस्ति भवन्तः भोजनकाले प्रष्टुं शक्नुवन्ति अयं सूपः लवणः सूपः वा माता कदाचित् विस्मृतवती लवणं स्थापयति तर्हि लवणः सूपः वा तद् लवणेन मिश्रीकृतमस्ति वा इत्यर्थः अलवणः सूपः इति भवति अन्यथा लवणः सूपः इति लवणशब्देन लवणेन संसृष्टः इत्यर्थे यः प्रत्ययः भवति तस्य लुक् लोपः भवति इत्याशयः पूर्वसूत्र विहितस्य इति शेषः पश्यतु पूर्वसूत्र विहितस्य इति शेषः इत्युक्ते तृतीयात् समर्थ लवण प्रातिपदिकात् संसृष्टे अर्थे उत्पन्नः यः प्रत्ययः भवति तस्य लुक् लोपः भवति अर्थात् लवण शब्दात् संसृष्टे इत्यर्थे ठक् प्रत्ययः भवति संसृष्टे इत्यर्थे ठक् प्रत्ययः तु भवति पूर्वम् उक्तम् अस्माभिः संसृष्टे अर्थे यः ठक् प्रत्ययः एतेन सूत्रेण अत्रापि ठक् प्रत्ययः भवति लवणेन संसृष्टम् इत्यर्थे ठक् प्रत्ययः भवति तस्य ठक् प्रत्ययस्य अनेन सूत्रेण लवणाद् लुक् इति सूत्रेण लुक् लोपः भवति तर्हि पश्यतु लवणेन संसृष्टः लवणः सूपः लवणं शाकं पश्यतु लवणं शाकम् अर्थात् शाके तत्र एतत् स्थापितमिति शाकः इति पुल्लिङ्गे भवति चेत् वेजिटेबल् इति भवति यत् पक्वं यद् वयं सब्जी इत्यर्थे शाकम् इति शब्दस्य प्रयोगं कुर्मः शाकः इति अपि अस्ति शाकः पुल्लिङ्गे अपि भवति तद् किं शाकः इत्युक्ते एतत् सर्वं भवति किं वेजिटेबल्स् इत्यर्थे शाकः इति उच्यते परन्तु पूर्वं यदा आदौ शाकशब्दः वस्तुतः पालक् इत्यादिकं भवति खलु पालक् यदा तादृशार्थे शाकस्य वस्तुतः प्रयोगः परन्तु अनन्तरकाले शाकशब्दः यथा तैलमिव पुनः शाकशब्दः इदानीं वेजिटेबल्स् इत्यर्थे शाकशब्दस्य प्रयोगः अस्ति परन्तु शाकम् इति पक्वं तत्र नपुंसकलिङ्गे भवति तद् लवणं शाकम् इति नपुंसकलिङ्गे तद्दर्श्यते लवणं शाकं लवणेन संसृष्टं शाकम् इत्यर्थे तत्र ठक् प्रत्ययः भवति लवणशब्दात् ठक् प्रत्ययस्य अनेन सूत्रेण लोपः भवति तर्हि लुक् भवति चेत् लवणम् इति रूपं भवति मुद्गाद् अण् मुद्गेन संसृष्टम् इत्यर्थे किं भवति संसृष्टे इति सर्वं तत्र अन्तर्भवति मुद्गेन संसृष्टम् इत्यर्थे मुद्गशब्दात् अण् प्रत्ययः भवति मुद्गः नाम किमस्ति मूङ्ग् मुद्गः नाम मूङ्ग् तर्हि मुद्गेन मुद्गैः संसृष्टः इत्यर्थे किं भवति अरे यार मौद्गः इत्युक्ते किं भवति किचडी मूङ्ग् दाल् किचडी तदस्ति किं भवति मौद्गः इति वदति तस्य किं नाम मौद्गः ओदनः इति अस्ति मौद्गः ओदनः इति वस्तुतः वयं तस्य कृते अस्माकं हस्ते एकः शब्दः अस्ति किचडी इति संस्कृते चेत् मौद्गः ओदनः मौद्गोदनः इति वक्तव्यं भवति मौद्गोदनः इति वस्तुतः मूङ्ग् दाल् खिचडी इति पूर्णार्थः भवति मौद्गोदनः इति खिचडी इति वदति चेत् भिन्नमपि भवति तत्र एतदपि भवितुमर्हति भवता प्रसिद्ध भवता तद् भगवत्
मोक्षगमनमार्गः अस्ति खलु भवतां किचडी एकमस्ति खलु किं साबुदाना किचडी इति वदति तत् तत् खादन्ति शनिवासरे या तर्हि साक्षात् तद् स्वर्गं नयति स्वर्गकामो यजेत इव स्वर्गकामो यजेत इव तद् तद् खादति चेत् साक्षात् मोक्षोपायमार्गेषु अन्यतमः अस्ति तत्र किं तद् वस्तुतः उपवासेषु बहु प्रसिद्धमस्ति किं साबुदाना इत्युच्यते तत् किचडी इति तर्हि एकं कामन् नेम् अस्ति यथा तैलं तत्रापि तैलमिव किचडी इति तैलमिव अस्ति तद् मूङ्ग् दाल् किचडी वा भवतु तुवर् दाल् किचडी वा भवतु साबुदाना किचडी वा भवतु मौद्गोदनः इत्युक्ते स्पेशल् मूङ्ग् दाल् किचडी इत्यर्थे भवता तादृशप्रयोगः करणीयः हास्टेल् छात्रैः यदा तथा प्रयोगः करणीयः मौद्गोदनः पश्यतु अद्य कति शब्दाः आगताः अद्य नवीनाः शब्दाः अस्तु इदानीम् अत्र मौद्गोदनेन सह वयम् अत्र इदानीं तिष्ठामः अन्ये शब्दाः श्वः